श्री हनुमद रक्षा स्तोत्रम्। वामे करे वैरिविदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे संकलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां
कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कं ददानमच्छा च सुवर्णवलं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे
भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजम् वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे वामे करे वैरिविदं वहन्तं शैलं परे सङ्कलहारटङ्कम् ददानमच्छा च सुवर्णवणं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दुर्भयां कलये मारुतात्मजम् वामहस्ते महाक्रच्छ दशाशिखरमर्दनम् उद्यदीषणकोदण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयशंशोभि मुखाम्भोजं हरिं भजे इति श्री हनुमद्रक्षास्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।